से अस्तु ओम नशोर में प्राणो अस्तु ओम अक्षोर में चक्षुरस्तु ओम कर्णयोर में श्रोत्रमस्तु ओम बाहोर में बलमस्तु ओम उर्वर में वोजो अस्तु ओम अरिष्टानि में अंगानि तनु तन्वा में सहस्रम्तु ओम भूर्भुवस्वः ओम भूर्भुवस्वद्यो ऋवा भोमना प्रोदेवे वावरेम न तस्यास्ते पृथ्वी देवे अय जेनी पृश्ते अग्नि मन्नद मन्ना, मन्ना द्यायाद दे ओम उद्बुध्यस्वाग्ने प्रतिजाग्रहे त्वमेष्टा पूरते सम सृजेतामयांच अस्मिन् सदस्ते अद्युक्तर अस्मिन् विश्वे देवा यजमानस्य सीधता ओम अयंत इद्मा आत्मा जात वेदस्ते नेद्यस्व वर्दस्व चेदा वर्दय चास्मान प्रजया पशुबेर ब्रह्मा वर्चसे नाना देन स्वाहा ನೇ ಜಾತ ವೇದಸೆ ಇಮ ಸಗ್ತ ಘತೈರ್ಬೋಧೆಯ ಥಿ ಅಸ್ಮ್ಯಾತನ ಓ ಸುಸಮ್ಯಾ ಶೋಚಸೆ ಘತಂ ತೀವ್ರಂ ಜುಹೋತನ ಅಗ್ನೇ ಜಾತ ವೇದಸೆ ಸ್ವಾಹ ಇದ್ನೇ ಜಾತ ವೇದಶೇ

समेदय स्वाहा इदमग्नये जातवेदसे इदं नमः ॐ अयन्त यद्मा आत्मा जातवेदस्य नेद्यस्व वर्धस्व चेत वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसे नानाद्येन समेधय स्वाहा इदमग्नये जातवेदसे इदं नमाम् ॐ अयन्त इद्मात्मा जातवेदस्य वर्धस्व चेद् वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसे नानादेन समेदय स्वाहा इदमग्नये जातवेदसे इदं नमाम् यन्त इद्मा आत्मा जातवेदस्य वर्धस्व चेद् वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसे नानादेन समेदय स्वाहा इदमग्नये जातवेदसे इदं नमः ॐ जात वेदस्ते नेजस्वर्धस्व चेदवर्धय चास्म प्रजया पशु वर्चसे नानाद्येन समेदय स्वाहा इदमग्न जातवेदसे इदम न मम ओम अदिते अनुमन्य ओम अनुमते अनुमन्य ॐ सरस्वत्यनुमन्यस्वा ॐ देवसवितः प्रशुवयज्ञं प्रशुवयज्ञपतिं भगाय दिव्यो गन्धर्व केतवोकेतन्नः पुनातु वाचस्पतिर्वाचं नः स्वदतु ॐ अग्नये स्वाहा इदमग्नये इदं नमः ॐ सोमाय स्वाहा इदं सोमाय इदं नमः ॐ प्रजापतये स्वाहा इदं प्रजापतये इदं नमः ॐ इन्द्राय स्वाहा इदमिन्द्राय इदं नमः ॐ भूरग्नये स्वाहा इदमग्नये इदं नमः ॐ वायवे स्वाहा इदं वायवे इदं ॐ स्वरादित्याय स्वाहा इदमादित्याय इदं ॐ स्वराग्निर्वाव्यादित्येभ्यः स्वाहा इदमग्निवाव्यादित्येभ्यः इदं नममाम् ओम यदस्य कर्मणो अत्यरीरिजम् यद्वानो नमः कर्म अग्निष्ठल स्वेष्टा क्रोध विद्या सर्वम् स्वेष्टम् सोदम् करोतु मे अग्नये स्वेष्टा क्रोधे सोदा हुदे सर्व प्रायः चिता समर्थयित्रे सर्वान कामांस समर्थय स्वाहा इदमग्नये शिष्टकृते इदं नममाम ओम प्रजापतये स्वाहा इदं प्रजापतये इदं नममाम ओम भूर्भुवः स्वाहा अग्नाय ओम सि पवस आसूर्ज्य मिशञ्चनः आरेबादस्व दुच्छुनां स्वाहा इदम्ग्न पवमनाय इदम नम ओम भोर्भुवस्व अग्निहृषि पवम पाँचन्य पुरोहितः तमे महे महागय स्वाह इदम्ग्न पवमनाय इदम नम ओम भूर्भुवस्व अग्नेवस्व स्व अर्च सुवीर ददत्रयिं मयि पोषं स्वाह इदमग्नये पवमानाय इदं न मो भूर्भुवस्वः प्रजापते न त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामस्ते जुगुमस्सन्नो वस्तु वयं श्याम स्वाहा इदं प्रजापतये इदं नमः ॐ त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो अवयासि शिष्टाः यजिष्टो वह्नितमः विश्वाद्वेषां श्रीप्रमुक्त्यस्मत् स्वाहा इदमग्ने वरुणाभ्याम् इदं नमः ॐ ष अग्ने अवमो बहुदि नेदिष्टो अस्या उशो वृष्ट्यौ अवयक्ष्वणो वरुणं रराणो व्रीहि मृळिकं सुहवो येदि स्वाहा इदमग्नि वरुणाभ्याम् इदं नम मा मे वरुण श्रुते हवमद्या च मुलय त्वामवस्युराचके स्वाहा इदं वरुणाय इदं नमः ॐ तया यामे ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः अहेलमानो वरुणेह बोध्यु रुशं समान वायुः प्रमोषि स्वाहा इदं वरुणाय इदं न म ॐ एते शतं वरुणये सहस्रं यज्ञयाः पाशा विदता महान्तः तेभिर्नो मद्य सविदोध विष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गाः स्वाहा इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुभ्यः स्वर्गेभ्यः इदं न मम ॐ अयाचाग्ने अस्य नभिषस्तिपाच्य सत्यमित्वमयासि अयानो यज्ञं वहस्य यानो देहि भेषजं स्वाहा इदमग्नये आयसे बुधुत्तमं वरुणपाशमस्मदवादमं विमध्यमं श्रधाय अथ वयमादित्यव्रते तवा नागसोऽ स्वाहा इदं वरुणाय आदित्याय अदितये च इदं नम ॐ भवतन्नः समनसौ सचेतसावसौ शिष्टं। मायज्ञपतिं जातवेदसौ शिवौ भवतमद्य नः स्वाहा इदं जातवेदोऽभ्याम् इदं नम माम् ओम अग्निरज्योदय जोदय अग्नि हे स्वाहा ओम मग्निरवर्चो ज्योतिरवर्चा स्वाहा।, स्वाहा ओम मग्निरज्योदय जोदय अग्नि हे ओम सजो देवे न सवित्रा सजो रात्रेन्द्र वर्त्या जेशानो अग्निरवेतो स्वाहा ओम भू रग्नाये प्राणाय स्वाहा इदमग्नये प्राणाय इदं नमः ॐ भुवर्वायवे अपानाय स्वाहा इदं वायवे अपानाय इदं नमः ॐ स्वरादित्याय व्यानाय स्वाहा इदमादित्याय व्यानाय इदं नमः ॐ भूर्भुवस्वरग्निवाव्यादित्येभ्यः प्राणापानव्यानेभ्यः स्वाहा इदमग्निवाव्यादितेभ्यः प्राणापानव्यानेभ्यः इदं न ॐ आपो ज्योतिरसो अमृतं ब्रह्म भूर्गुवः स्वरों स्वाहा ॐ येदं देवगणाः पितरचोपासदेतया मामध्यमेधयाग्ने मेदा विनम कुरस्वाहा ओम विश्वानि देव सवितर् दोरितानि परासुवा ग्यत भद्रं तन्ना स्वाहा ओम अग्नेनय सुपथाराये अस्मान विश्वरि देव वयनानि विद्वान इयाद्यस्माद्योहरान मेनो भोइष्टांते नमः उक्तिम विदेम स्वाहा